ഹരിോം ശ്രീമന്നാരായണീയം ദശകം ഇരുപത്തിയാറ് ഗജേന്ദ്രമോക്ഷം ഇന്ദ്രിയുപ്ന പാണ്ഡ്യകണ്ടാദിരാജസ്ത്ഭക്തൗ ക ത്സേവായാ മഗ്നധീരാകാതമാതിഥ്യകാമം कुम्भोद्भूति सम्भृत स्तब्धात्मा त्वं हस्तिभूयं भजेति शब्दाधैनं प्रत्यगात् सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोधेर्मध्यभाजित्रिकूडे क्रीडन् शैले वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदानप्रजानन् कदाचित् शैलप्रान्ते कर्मतान्दः सरस्यां सार्धं हु हुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि सुगानां त्वत्सेवाया वैभवाद् दुर्निरोधं युद्यन्तं तं वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोऽन्यगादित् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरिकारुण्यवेगात् तार्क्ष्यारूढप्रेक्षितो भूपुरस्ताद् सर्वत्र गोविन्द नाम गोविन्द गोविन्द नारायण अखिलगुरो स्ते नारायण अखिलगुरो भगवण अखिलगुरो भगवन्नमस्ते हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारिहि गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य दे दीप्यते स्म एतद्वृत्तं त्वां च मां च प्रगेयो गायेत् भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गदस्त्वं धिष्ण्यं विष्णो पाहि वातालयेश सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द हरि ओम्